Don't forget to like, comment, share and subscribe. Like this video to show your support. Leave a comment below. We'd love to hear your thoughts or questions. Share this video with friends who might enjoy it. And don't forget to subscribe and turn on notifications so you never miss an update. Your support means everything to us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको युवराज भट्टराई मुख्यवार्ताः प्रधानमन्त्री श्री नरेन्द्र मोदी फ्रांसस्य राष्ट्रपति इमैनुअल मैक्रो वर्य च भारत फ्रांस रणनीतिक साहमत्यं कृतवन्तौ उभाभ्यामपि तत्र मार्सिले नगरे भारतस्य प्रथमस्य नूतन वाणिज्य दूतावासस्य संयुक्तरूपेण कृतम् उद्घाटनम् भारतस्य खुदरा इति विकीर्ण मुद्रास्फीति जनवरी मासे अपचीय प्रतिशतं 0.3 आगतम् यद्धि पञ्चमासेषु निम्नतमः स्तरः वर्तते अद्य माघपूर्णिमायाः शुभावसरे 69,00,000 श्रद्धालवः त्रिवेणी संगमे कृतवन्तः पुण्यावगाहनम् अपि च पुरुष क्रिकेट क्रीडायां भारतेन अहमदाबाद क्रीडाङ्गणे इंग्लैण्ड दलं विरुध्य तिसॄणां स्पर्धानाम् एकदिवसीय श्रृंखलायाः अन्तिमे द्वन्द्वे 57-300 धावनाङ्कानां लक्ष्यम् उपस्थापितम् बैडमिण्टन क्रीडायां चीनस्य किंगदाओ मध्ये एशिया मिश्रित दलस्य चैम्पियनशिप इति विजेत्री स्पर्धायाः प्रागुपन्त्यचक्रं प्राप्तमस्ति भारतम् अथ वार्ताः विस्तरेण फ्रांसदेशस्य ऐतिहासिके मार्सिले नगरे प्रधानमन्त्रिणा श्रीमोदिना फ्रांसदेशस्य राष्ट्रपतिना इमैनुअल मैक्रो इत्यमुना च संयुक्तरूपेण प्रथम भारतीय वाणिज्य दूतावासस्य कृतम् उद्घाटनम् एतस्य वाणिज्य दूतावासस्य उद्घाटनं फ्रांसदेशस्य मार्सिले नगरे जातमस्ति एतन्नगरं भारतस्य भविष्यकालिक परियोजनाः निध्याय अतिशय महत्वपूर्णं वर्तते ध्येयमस्ति यत् प्रधानमन्त्री मोदी फरवरी 10 फ्रांसदेशस्य यात्रायां वर्तते अद्य तस्य यात्रायाः अन्तिमं दिनमस्ति एतस्य पश्चात् प्रधानमन्त्री मोदी अमेरिकायाः 2 दिवसीय यात्रायां गमिष्यति तत्र हि वाणिज्य दूतावासस्य उद्घाटनात् प्राग् उभाभ्यामपि नेतृभ्यां नगरे भारतीय प्रवासिभिः जनैः साकं सम्भाषणमपि आचरितम् एताभ्यां मजार ग्युज युद्धभूमौ प्रथमे द्वितीये च विश्वयुद्धे हुतिङ्गतेभ्य भारतीय सैनिकेभ्य श्रद्धाञ्जलयोऽपि समर्पिताः पेरिस नगरे उच्चस्तरीयाणाम् उपवेशनानां श्रृंखलायाः समापनानन्तरं श्रीमोदी फ्रांसदेशीयो राष्ट्रपतिः च अद्य प्रातः एव मार्सिले नगरं प्राप्तवन्तौ आस्तम् मार्सिले नगरे भारतीय समुदायेन एतयोः आगमने अत्युत्साहेन उल्लासपूर्वकं स्वागतीकरणं कृतमासीत् अतः पूर्वं भारत फ्रांस देशाभ्यां प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः 2 दिवसीय यात्रायाः अवसरे स्वीय कार्यनीतिक साहमत्यमपि सुदृढीकृतमस्ति एतस्मिन् अवसरे देशद्वयेन प्रौद्योगिकी नागरिक परमाणु ऊर्जा पर्यावरण स्थिरता सांस्कृतिक विनिमय सन्निवेषु प्रकरणेषु महत्वपूर्ण अन्येषु साहमत्येषु चापि हस्ताक्षराणि कृतानि सन्ति एतैः साहमत्यैः भारत फ्रांसयोः मध्ये रणनीतिक सम्बन्धाः अतोऽपि दृढतराः भविष्यन्ति अथ च उभयोः देशयोः मध्ये सहयोग भावनापि वर्धिष्यते द्विपक्षीय सम्भाषणावसरे प्रधानमन्त्री मोदी राष्ट्रपतिः मैक्रो च भारत फ्रांस रणनीतिक कार्यनीतिक साहमत्य कृते स्वीयां सुदृढ़ प्रतिबद्धतामपि प्रकटितवन्तौ एतस्य पश्चात् मार्सिले नगरं सम्प्राप्य प्रतिनिधिमण्डलस्तरीया मन्त्रणा जाता आसीत् अस्मिन् अवसरे प्रधानमन्त्री श्री नरेन्द्र मोदी पेरिस नगरे फ्रांस राष्ट्रपतिना साकं भारत फ्रांस देशयो सीईओ फोरम इत्याख्यं मञ्चं समबोधयत् प्रोक्तवान् च यत् भारतस्य व्यवसाय अनुकूलाः नीतयः 47-2000 वर्षपर्यन्तं विकसितं भारतम् इति लक्ष्यस्य प्राप्तये विकासं वर्धयितुं सन्ति तत्पराः प्रधानमन्त्री श्री नरेन्द्र मोदी प्रत्यपादयत् यत् भारतम् आर्टिफिशियल इंटेलिजेंस इति कृत्रिम बुद्धिमत्ता क्षेत्रे उल्लेखनीयां प्रगतिं करोति श्रीमोदी विश्वस्य एआई क्षेत्रस्य जनान् अध्यर्थयत् यत् ते भारतम् आगत्य निवेशं कुर्वन्तु भारतस्य युवबले च विश्वासं कुर्वन्तु प्रधानमन्त्रिणा पेरिस नगरे एआई एक्शन समिट इत्याख्ये सम्मेलने गूगल समवायस्य सीईओ अधिकारिणा सुन्दर पिचई वर्येण साकं सम्भाषणानन्तरम् एषा टिप्पणी कृता
श्री पिचैवर्येण एतत् सम्भाषणम् आशावर्धकं प्रतिपादितम्। सामाजिक सञ्जालीय सन्देशे श्री पिचाई व्यलिखत् यत् मोदिना साकं मन्त्रणावसरे एआई द्वारा भारते आनेष्यमाणानाम् अविश्वसनीयानाम् अवसराणां तेषां पद्धतीनां च विषये भृशं चर्चा जाता। भारतस्य खुदरा विकीर्ण मुद्रास्फीतिः जनवरी मासे अपचीय प्रतिशतं 0.3 आगतं, यद्धि पञ्चमासेषु निम्नतरः स्तरः वर्तते। सांख्यिकी कार्यक्रम कार्यान्वयन मन्त्रालयेन प्रकाशितस्य अंकत्रानुसारेण एतत् सर्वं विवरणं प्रतिपादितमस्ति। अद्य अशेषेऽपि देशे सन्त रविदासस्य जन्मजयन्ती महता हर्षोल्लासेन परिपाल्यते। सन्त रविदासस्य नाम 15 शताब्द्याः भारतस्य महनीय साधुषु, दर्शनशास्त्रिषु, कविषु, समाज परिष्कारेषु परिगण्यते। सन्त रविदास निर्गुण सम्प्रदायस्य नेतृत्वकर्ता साधुः अवर्ततः। अद्य अस्य जन्मजयन्त्यवसरे राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च देशवासिभ्यः मंगलकामाः वितरितवन्तः। शृण्वन्तु तावत् मोदिनो वक्तव्यम्। रविदास जी उस भक्ति आंदोलन के महान संत थे जिसने कमजोर और विभाजित हो चुके भारत को नई ऊर्जा दी। रविदास जी ने समाज को आजादी का महत्व भी बताया था और सामाजिक विभाजन को भी पाटने का काम रविदास जी ने समता और समरसता की शिक्षा भी दी। मैं देश और दुनिया भर के सभी श्रद्धालुओं को संत रविदास जी की जन्म जयंती और माघी पूर्णिमा की हार्दिक बधाई देता हूं। जय गुरु रविदास। श्रीराम जन्मभूमि मन्दिरस्य मुख्यार्चकः सतेन्द्रदासः जी महाराजस्य साकेतवासः जातोऽस्ति। अद्य माघपूर्णिमायाः पवित्रदिनस्य प्रातः प्रायः 7 वादने पीजीआई चिकित्सालये लखनऊ नगरे अन्तिमश्वासः अमुना गृहीतः। सतेन्द्रदास जी महाराजः 93 वर्षात् श्रीरामलला भगवतः सेवनं पूजनं च कुर्वन् आसीत्। अस्मिन् अवसरे सर्वैः शोकसंवेदना प्रकटीकृता अस्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। माघ पूर्णिमायाः शुभावसरे प्रत्युषकालादेव अपार उत्साहेन श्रद्धया च साकं श्रद्धालवः पुण्यस्नानं कृत्वा मातुः गंगायाः पूजार्चनां कुर्वन्ति। शृण्वन्तु तावत् अस्माकं वार्ताहरस्य महाकुम्भ विवरणम्। अद्य प्रयागराज नगरस्य पुण्ये महाकुम्भे माघ पूर्णिमायाः स्नानस्य शुभावसरे सम्प्राप्तं 59 लक्षाधिकैक सहस्र भक्ताः संगमे पवित्रं स्नानम् अकुर्वन्। माघ पूर्णिमायां गंगा, यमुना, सरस्वती इत्येतेषां नदीनां संगमस्थाने स्नानं शुभं भवति इति मन्यते। अत एव स्नानस्य महती प्रासंगिकता अस्ति। अस्मिन् वर्षे 10 लक्षतः अधिकाः कल्पवासिनः आयोजिते भव्योत्सवे महाकुम्भे कल्पवासस्य विशेषानुष्ठानस्य समाप्तिः अपि भवति। अद्यावधि प्रायः 55 लक्षाधिक 47 कोटि संख्यकाः भक्ताः पवित्रं स्नानं समाचरितवन्तः। विश्वस्य बृहत्तमः धार्मिक समागमः इति मान्यतां प्राप्तं महाकुम्भमेलकं जनवरी मासस्य 13 दिनाङ्के आरब्धम्। इदं हि सम्पूर्ण जगतः भक्तान् आश्रयत्। संस्कृत वार्ता कक्षतः पुनीत त्रिपाठी। अद्य महर्षे दयानन्द सरस्वती वर्यस्यापि जन्मजयन्ती वर्तते। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य महतो विचारकस्य, समाज परिष्कारकस्य, प्रखर राष्ट्रवादिनश्च महर्षि दयानन्द सरस्वती वर्यस्य जन्मजयन्त्याः पावनावसरे श्रद्धाञ्जलिन् अर्पितवान्। प्रधानमन्त्रिणा सामाजिक सञ्जालीये एकस्मिन् सन्देशे प्रोक्तं यत् महर्षि दयानन्दः आजीवनं समाजे अज्ञानताम्, अन्धविश्वासम्, आडम्बरं च विरुध्य जागरूकीकरणे निरतः आसीत्। सम्प्रति क्रीडा वार्ता। पुरुष क्रिकेट क्रीडायां भारतेन अहमदाबाद क्रीडाङ्गणे इंग्लैण्ड दलं विरुध्य तिसृणां स्पर्धानां एकदिवसीय श्रृंखलायाः अन्तिमे द्वन्द्वे 57-300 धावनाङ्कानां लक्ष्यम् उपस्थापितमस्ति। अथ च बैडमिण्टन क्रीडायां चीनस्य किंग दाओ मध्ये एशिया मिश्रित दलस्य चैम्पियनशिप इति विजेतृ स्पर्धायाः प्रागुपान्त्यचक्रं
भारतं प्रविष्टमस्ति। विदेश सचिवः विक्रम मिस्रीवर्यः अद्य प्रोक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रो स्वीय वार्तायाः अवसरे यूरोप पश्चिमेशिया भारत प्रशान्त क्षेत्रे भूराजनीतिक घटनाक्रमेषु विचाराणां विनिमयं कृतवन्तः। एतत् सर्वं मार्सिल नगरे तैः वार्ताहरेभ्यः प्रस्तुतम् इति वार्ताः।